श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द। अथ श्रीमद्भागवते प्रथमस्कन्धे नवमोऽध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागात् यत्र देवव्रतोऽपतत्। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागात् यत्र देवव्रतोऽपतत्। तदा ते भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्राः व्यासधौम्यादयस्तथा। भगवान् अपि विप्रर्षे रथेन स धनञ्जयः सतैर्व्यरोचत नृपः कुबेर इव गुह्यकैः। दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगाः सहचक्रिणा। तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं। पर्वतो नारदो धौम्यः भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदः त्रितो गृत्समदो असितः कक्षीवान् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः। अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो अमलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः। तान् समेतान् महाभागान् उपलभ्य वसूत्तमः पूजयामास धर्मज्ञः देशकालविभागवित्। कृष्णं च तत्प्रभावज्ञः आसीनं जगदीश्वरं हृदि स्थं पूजयामास माययोपात्तविग्रहं। पाण्डुपुत्रान् उपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैः अन्धीभूतेन चक्षुषाम्। अहो कष्टम् अहो न्यायं यद्यूयं धर्मनन्दनाः जीवितुं नार्हतः क्लिष्टं विप्रधर्माच्युताश्रयाः। संस्थिते अतिरथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः। सर्वं कालकृतं मन्ये भवतां च यदप्रियं स पालो यद्वशे लोकः वायोरिव घनावलिः। यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपत्। न ह्यस्य कर्हिचिद्राजन् पुमान् वेदविधित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि हि। तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो अनाथा नाथ पाहि प्रजाः प्रभो। एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन् मायया लोकं गूढश्चरति वृष्णिषु। अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप। यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृदाद् अथ सारथिं। सर्वात्मनः समदृशः ह्यद्वयस्यानहङ्कृतेः तत्कृतम् अतिवैषम्यं निरवध्यस्य न क्वचित्। तथाप्येकान्तभक्तेषु पश्य भूपानुकम्बितं यन्मे सून्त्यजदः साक्षात् कृष्णो दर्शनमागतः। भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः। स देवदेवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हि नोम्यहं। प्रसन्नः सारुणलोचनोल्लसत् मुखाम्बुजो ध्यानपथश्चतुर्भुजः। सूत उवाच युधिष्ठिरस्तदाकर्ण्य शयानं शरपञ्जरे अपृच्छत्
विविधान् धर्मान् ऋषीणां चानुशृण्वताम् पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्याम् आम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योः वाञ्छितस्तूत्तरायणः तदोपसंहृत्य गिरः सहस्रणीः विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते अमीलितदृग्व्यधारयत् विशुद्धया धारणया हताशुभः तदीक्षयैवाशु गतायुधव्यथः निवृत्तसर्वेन्द्रियवृत्तिविभ्रमः तुष्टावजन्यं विसृजन् जनार्दनम् श्रीभीष्मोवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वदपुङ्गवे विभूम्नि स्वसुखमुपगदे क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरळककुलावृताननाब्जं विजयसखे रतिरस्तु मे नवद्या युधितुरगरजो विधूम्रविश्वक् कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरैः विभिद्यमानत्वचि विलसत् कवचेस्तु कृष्णात्मा सपति सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृतवति पार्थसखे रतिर्ममास्तु व्यवहितपृतनामुखं निरीक्ष्य स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमतिमहरत् आत्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञां ऋतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच्छलद्गुः हरिरिव हन्तुमिभं गतोत्तरीयः शितविशिखहतो विशीर्णदंशः क्षदज परिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुडुम्ब आत्ततोत्रे धृतहयरश्मिनि तच्छ्रियक्षणीये भगवति रतिरस्तु मे मुमुर्षोः यमिह निरीक्ष्य हता गदाः स्वरूपं ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवध्वः मुनिगणनृपवर्यसङ्कुलेन्दः सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपपेद ईक्षणीयः मम दृशिगोचर एष आविरात्मा तमिममहमजं शरीरभाजां हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूत भेदमोहः सूत उवाच कृष्ण एवं भगवति मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तश्वास उपारमत् सम्पद्यमानम् आज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनात्यये तत्र दुन्दुभयो नेदुः देवमानववादिताः शशंसुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परेतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितो अभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययः पुनः ततो युधिष्ठिरो गत्वा
सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।